तिरुपतिः। एकदा नारदः महाविष्णुं द्रष्टुं गतः। वार्तालापमध्ये भरतखण्डे पूर्वभागे स्थितस्य शेषाचलनामकस्य सप्तपर्वतानां समूहस्य सौन्दर्यं बहु श्लाघितवान्। अनन्तरं कदाचित् विष्णुः परिसरे विहरन् शेषाचलम् आगतवान्। तत्रत्यां प्रकृतिसौन्दर्यं दृष्ट्वा सः अतीव सन्तुष्टः। सः एकस्याः शिलायाः उपरि उपविश्य ध्याने मग्नः अभवत्। किञ्चित् कालानन्तरं विष्णुः ततः उत्थाय गतवान्, किन्तु तस्य निर्गमनानन्तरमपि शिलायाः उपरि तदीयं प्रतिरूपं तत्रैव स्थितम्। तस्मिन् प्रतिरूपे विष्णोः अंशः तथैव आसीत्। कालान्तरे तं विग्रहं परितः वृक्षाः, वाल्मीकाः च स्वेच्छया प्रवृद्धाः। तत्प्रान्ते स्थितेन केनचित् पशुपालकेन परिशीलितं यत् एका गौः प्रतिदिनं सम्मूहतः गत्वा पर्वतमारुह्य प्रत्यागच्छति इति। सा गौः गृहे क्षीरं न दोग्धि। किमर्थम् एषा एवं करोति इति ज्ञातुं सः गोपालकः एकदा ताम् अनुसृतवान्। गौः पर्वतमारुह्य एकत्र गुल्मस्य पार्श्वे स्थितवती। तस्याः ऊधस्थः क्षीरं धाराकारेण आगतम्। एतद् गोपालकः परिशीलितवान्। तत्र विग्रहः अस्ति इत्यपि सः ज्ञातवान्। एतेन आश्चर्यचकितः भीतः च सः धावन् पर्वतात् अवतीर्णः। पशुपालकः आत्मना दृष्टं विषयं महाराजाय सूचितवान्। राजा पर्वतमारुह्य वाल्मीके स्थितं विष्णुविग्रहं दृष्टवान्। पार्श्वे स्थितस्य अन्यपर्वतस्य शिखरे तं विग्रहं प्रतिष्ठाप्य मन्दिरं निर्मितवान्। कश्चन शिल्पी स्वकौशलेन विग्रहम् इतोपि सुलक्षणोपेतं कृतवान्। सप्ताचलाधीशः वेङ्कटेश्वरः इति प्रसिद्धिं प्राप्तवन्तं विष्णुं परिणेतुं लक्ष्मीदेवी आकाशराजस्य गृहे पद्मावती देवी नाम्ना अवतारं प्राप्तवती। पद्मावती सौन्दर्यस्य राशिः एव आसीत्। एकदा वेङ्कटेश्वरः अरण्येषु सञ्चरन् पद्मावतीं दृष्टवान्। परस्परदर्शनेन तयोः अनुरागः उत्पन्नः। वेङ्कटेश्वरः पद्मावत्योः विवाहः सवैभवं सम्पन्नः। तिरुमलस्य पादतले स्थिते आलये पद्मावती जनैः पूज्यमाना स्थिता। अस्माकं देशस्य सुप्रसिद्धदेवालयेषु अन्यतमः अस्ति तिरुपतिदेवालयः। एतस्य पुनर्निर्माणे चतुर्भिः राजभिः विशेषतया परिश्रमः कृतः। अतः देवालयस्य सुविशालं प्राङ्गणम् अस्ति। मन्दिरशिखरं च सुवर्णफलकैः आवृतम् अस्ति। प्रतिदिनं देशस्य विविधकोणेभ्यः समागताः भक्ताः देवाय धनकनकादिकं समर्पयन्ति। एवम् आगतेन धनेन अनेकाः विद्यासंस्थाः, आरोग्यकेन्द्राणि च प्रचलन्ति। सीतारामलक्ष्मणाः अस्मिन् दिव्यस्थले वासं कृतवन्तः इति पुराणेषु उल्लेखः अस्ति। तेषां वासस्थानं स्वामितीर्थ नाम्ना प्रसिद्धम् अस्ति। विष्णुः प्रथमम् अस्मिन् पर्वतशिखरे यत्र पादौ स्थापितवान् तत्र इदानीं विष्णुपादचिह्नाङ्कितं शिलाफलकं दृश्यते। अस्मिन् देवालये स्थितः विग्रहः मन्दहासं प्रकटयति इव अतीव मनमोहकः अस्ति। विग्रहः मणिमाणिक्यैः, अमूल्यैः सुवर्णाभरणैः च अलङ्कृतः दृश्यते। सप्ताचलाधीशस्य वेङ्कटेशस्य दर्शनं भक्तिमुक्तिदायकम् इति भक्तानां विश्वासः।